श्री गणेशाय नमः। श्री दुर्गादेवै नमः। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेन चण्डी जापे शुभो भवेत्। नाकवचं नार्गलास्तोत्रं कीलकं नारहस्यकं नासूक्तं नापि ध्यानं च नान्यासो न च वार्चनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन सव्योनिरिव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं। पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं हूं क्लीं जूं सः ज्वालया ज्वालया ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ज्वल हं सं लं शं फट् स्वाहा। नमस्ते रुद्ररूपिणे नमस्ते मधुमर्दिनी। नमः कैटभहारिणे नमस्ते महिषार्दिनी। नमस्ते शुभन्त्रै च निशुम्भासुरघातिनी। जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायि ह्रींकारी प्रतिपालिका। क्लींकारी कामरूपिणे बीजरूपे नमस्तुते। चामुण्डा चण्डघाती च यैकारी वरदायिनी। विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धाम धीं धूं दुर्जटे पत्नी। वां वीं बुं वाग्दीश्वरी। क्रां क्रीं क्रूं कालिका देवी। शां शीं शूं मे शुभं कुरु। हुं हुं हुंकार रूपिणे जं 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 जम्बनादिनी। भ्रां भ्रीं भ्रं भैरवी भद्रे भवानै ते नमो नमः। अं कं चं टं तं पं यं शं बीं दुं ऐं वीं हं क्षं। धिजाग्रं धिजाग्रं त्रोट्य त्रोट्य दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा। खां खीं खूं खेचरी तथा। सां सीं सूं सप्तशती देव्या। मन्त्रसिद्धि कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागृति हेतवे। अभक्ते नैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत्। न तस्य जायते सिद्धि ररण्यरोदनं यथा। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेन चण्डी जापे शुभो भवेत्। नाकवचं नार्गलास्तोत्रं कीलकं नारहस्यकं नासूक्तं नापि ध्यानं च नान्यासो न च वार्चनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन सव्योनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं ॐ क्लीं जूं सः ज्वालया ज्वालया ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं सं लं शं फट् स्वाहा। नमस्ते रुद्ररूपिणे नमस्ते मधुमर्दिनी नमः कैटभहारिणे नमस्ते महिषार्दिनी। नमस्ते शुभन्त्रै च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायि ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणी बीजरूपे नमस्तुते। चामुंडा चंडघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मंत्ररूपिणी। धाम धीं धूं दुर्जटे पत्नी वां वीं बुं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुंकार रूपिणी जं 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 जम्बनादिनी भ्रां भ्रीं भ्रं भैरवी भद्रे भवानै ते नमो नमः। अं कं चं टं तं पं यं शं बीं दुं ऐं वीं हं क्षं धिजाग्रं धिजाग्रं त्रोट्य त्रोट्य दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्तशती दैव्या मंत्रसिद्धि कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मंत्रजागृति हेतवे अभक्ते नैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् नातस्य जायते सिद्धि ररण्यरोदनं यथा। शिव उवाच शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेन चण्डीजापः शुभो भवेत्। नाकवचं नार्गलास्तोत्रं कीलकं नारहस्यकं नासूक्तं नापि ध्यानं च नान्यासो न च वाचनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन सव्योनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं ॐ क्लीं जूं सः ज्वालया ज्वालया ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं सं लं शं फट् स्वाहा। नमस्ते रुद्ररूपिणे नमस्ते मधुमर्दिनी नमः कैटभहारिणे नमस्ते महिषार्दिनी। नमस्ते शुभन्त्रै च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायि ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणे बीजरूपे नमस्तुते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं दुर्जटे पत्नी वां वीं वुं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुंकार रूपिणे जं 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 जम्बनादिनी भ्रां भ्रीं भ्रं भैरवी भद्रे भवानै ते नमो नमः। अं कं चं टं तं पं यं शं वीं दुं ऐं वीं हं क्षं धिजाग्रं धिजाग्रं त्रोट्य त्रोट्य दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्तशती दैव्या मन्त्रसिद्धि कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मन्त्रजागृति हेतवे अभक्ते नैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धि ररण्यरोदनं यथा। शिव उवाच शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेन चण्डी जापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च नान्यासो न च वाचनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन सव्योनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अत्मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ग्लौं ऊं क्लीं जूं सः ज्वालया ज्वालया ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं सं लं शं फट् स्वाहा। नमस्ते रुद्ररूपिणे नमस्ते मधुमर्दिनी नमः कैटभहारिणे नमस्ते महिषार्दिनी। नमस्ते शुभन्त्रै च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायि ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्यै बीजरूपे नमस्तुते। चामुंडा चंडघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मंत्ररूपिणी। धाम धीं धूं दुर्जटे पत्नी वां वीं बुं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुंकार रूपिण्यै जं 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 जम्बनादिनी भ्रां भ्रीं भ्रं भैरवी भद्रे भवानै ते नमो नमः। अं कं चं टं तं पं यं शं बीं दुं ऐं वीं हं क्षं धिजाग्रं धिजाग्रं त्रोट्य त्रोट्य दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्तशती दैव्या मंत्रसिद्धि कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मंत्रजागृति हेतवे अभक्ते नैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् नातस्य जायते सिद्धि ररण्यरोदनं यथा। शिव उवाच शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेन चण्डी जापः शुभो भवेत्। नाकवचं नार्गलास्तोत्रं कीलकं नारहस्यकं नासूक्तं नापि ध्यानं च नान्यासो न च वर्चनं। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन सव्योनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं। पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ग्लौं ऊं क्लीं जूं सः ज्वालया ज्वालया ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटभहारिण्यै नमस्ते महिषार्दिनी। नमस्ते शुभन्त्रै च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायि ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिण्यै बीजरूपे नमस्तुते। चामुंडा चंडघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मंत्ररूपिणी। धाम धीं धूं दुर्जटे पत्नी वां वीं बुं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी। शां शीं शूं मे शुभं कुरु। हुं हुं हुंकार रूपिणै जं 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 जम्बनादिनी भ्रां भ्रीं भ्रं भैरवी भद्रे भवानै ते नमो नमः। अं कं चं टं तं पं यं शं बीं दुं ऐं बीं हं क्षं धिजाग्रं धिजाग्रं त्रोट्य त्रोट्य दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्तशती दैव्या मन्त्रसिद्धि कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मन्त्रजागृति हेतवे अभक्ते नैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् नातस्य जायते सिद्धि ररण्यरोदनं यथा। शिव उवाच शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेन चण्डी जापे शुभो भवेत्। नाकवचं नार्गलास्तोत्रं कीलकं नारहस्यकं नासूक्तं नापि ध्यानं च नान्यासो न च वार्चनम्। कुञ्जिका पाठमात्रेण दुर्गा पाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन सव्यो निरिपार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिध्येत् कुञ्जिका स्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ग्लौं ऊं क्लीं जूं सः ज्वालया ज्वालया ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिणे नमस्ते मधुमर्दिनी नमः कैटभहारिणे नमस्ते महिषार्दिनी। नमस्ते शुभन्त्रै च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायि ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणी बीजरूपे नमस्तुते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं दुर्जटे पत्नी वां वीं बुं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुंकार रूपिणी जं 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 जम्बनादिनी भ्रां भ्रीं भ्रं भैरवी भद्रे भवानै ते नमो नमः। अं कं चं टं तं पं यं शं बीं दुं ऐं बीं हं क्षं धिजाग्रं धिजाग्रं त्रोट्य त्रोट्य दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा। खां खीं खूं खेचरी तथा सां सीं सूं सप्तशती दैव्या मन्त्रसिद्धि कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मन्त्रजागृति हेतवे अभक्ते नैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धि ररण्ये रोदनं यथा। शिव उवाच शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमं येन मन्त्रप्रभावेन चण्डी जापः शुभो भवेत्। न कवचं नार्गलास्तोत्रं कीलकं न रहस्यकं न सूक्तं नापि ध्यानं च नान्यासो न च वार्चनं। कुञ्जिका पाठमात्रेण दुर्गा पाठफलं लभेत् अतिगुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन सव्योनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे ॐ ग्लौं ऊं क्लीं जूं सः ज्वालया ज्वालया ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिणे नमस्ते मधुमर्दिनी नमः कैटभहारिणे नमस्ते महिषार्दिनी। नमस्ते शुभन्त्रयी च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायि ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणी बीजरूपे नमस्तुते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं दुर्जटे पत्नी वां वीं वूं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुंकार रूपिणी जं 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 जम्बनादिनी भ्रां भ्रीं भ्रं भैरवी भद्रे भवानै ते नमो नमः। अं कं चं टं तं पं यं शं वीं दुं ऐं वीं हं क्षं धिजाग्रं धिजाग्रं त्रोट्य त्रोट्य दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्तशती दैव्या मन्त्रसिद्धि कुरुष्व मे। इदं तु कुञ्जिका स्तोत्रं मन्त्रजागृति हेतवे अभक्ते नैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धि ररण्ये रोदनं यथा। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेन चण्डीजापः शुभो भवेत्। नाकवचं नार्गलास्तोत्रं कीलकं नारहस्यकं नासूक्तं नापि ध्यानं च नान्यासो न च वाचनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन सव्योनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं। पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अथ मन्त्रः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं हूं क्लीं जूं सः ज्वालया ज्वालया ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं सं लं शं फट् स्वाहा। नमस्ते रुद्ररूपिणे नमस्ते मधुमर्दिनी नमः कैटभहारिणे नमस्ते महिषार्दिनी। नमस्ते शुभन्त्रयी च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायी ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणी बीजरूपे नमस्तुते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धाम धीं धूं दुर्जटे पत्नी वां वीं बुं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुंकार रूपिणी जं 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 जम्बनादिनी भ्रां भ्रीं भ्रं भैरवी भद्रे भवानै ते नमो नमः। अं कं चं टं तं पं यं शं बीं दुं ऐं वीं हं क्षं धिजाग्रं धिजाग्रं त्रोट्य त्रोट्य दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्तशती दैव्या मन्त्रसिद्धि कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागृति हेतवे अभक्ते नैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् न तस्य जायते सिद्धि ररण्यरोदनं यथा। शिव उवाच। शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम्। येन मन्त्रप्रभावेन चण्डीजापः शुभो भवेत्। नाकवचं नार्गलास्तोत्रं कीलकं नारहस्यकं नासूक्तं नापि ध्यानं च नान्यासो न च वाचनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन सव्योनिरिव पार्वती। मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिध्येत् कुञ्जिकास्तोत्रमुत्तमम्। अत्मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं ॐ क्लीं जूं सः ज्वालया ज्वालया ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विच्चे ज्वल हं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपिणे नमस्ते मधुमर्दिनी नमः कैटभहारिणे नमस्ते महिषार्दिनी। नमस्ते शुभन्त्रै च निशुम्भासुरघातिनी जाग्रतं हि महादेवी जपं सिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपायि ह्रींकारी प्रतिपालिका क्लींकारी कामरूपिणे बीजरूपे नमस्तुते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यं नमस्ते मन्त्ररूपिणी। धाम धीं धूं दुर्जटे पत्नी वां वीं वुं वाग्दीश्वरी क्रां क्रीं क्रूं कालिका देवी शां शीं शूं मे शुभं कुरु। हुं हुं हुंकार रूपिणे जं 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 जम्बनादिनी भ्रां भ्रीं भ्रं भैरवी भद्रे भवानै ते नमो नमः। अं कं चं टं तं पं यं शं बीं दुं ऐं बीं हं क्षं धिजाग्रं धिजाग्रं त्रोट्य त्रोट्य दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खूं खेचरी तथा सां सीं सूं सप्तशती देव्या मन्त्रसिद्धि कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागृति हेतवे अभक्ते नैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं पठेत् नातस्य जायते सिद्धि ररण्यरोदनं यथा।